श्री वरदमूर्तये नमः। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं हरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं कलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं रुद्रं वश्मि सत्यं वश्मि आवत्वं माम् अववक्त्रारम् अवशोत्रारम् अवरात्रारम् अवधात्रारम् अवायुजानमवशिष्यम् अवपश्चातातर अवपुरस्तातर अवतरातातर अवदक्षिणातातर अवजोत्थवातातर अवतरातातर सर्वतो मां पाहि पाहि समन्तातर त्वं वानमयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वां सच्चिदानन्दविधियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वयैवैषते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नमः त्वं चत्वारिवा प्रधानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधायसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्रं विष्णुस्त्रं रुद्रस्त्रं इन्द्रस्त्रम् अग्निस्त्रं वायुस्त्रं सूर्यस्त्रं चन्द्रमास्त्रं ब्रह्मभूर्भुवस्वरूं गणातिपूर्वमुच्चाय वर्णादिन्तरनन्तरम् अनुस्वारा प्रतरः अरथेन्दुरसीतं तारेण रुद्रम् एतत्तोऽनुस्वरूपम् अकारः भूवरूपम् अकारो मध्यरूपम् अनुस्वारशान्तरूपं बिन्दुररुद्धररूपं नादसन्धानं सैदासन्धि सैषा गणेषु विद्या धनकऋषिः विद्युत्कायन्द्री तन्नः गणपते देवताः ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्त्रं चतुरहस्त्रं पाशमङ्कुशधारिणं रदं च वरदं हस्त्रे विद्वानं भूषगध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पैः सुपूजितं भक्तानुगम्बितं देवं जगत्करणं अच्युतम् आविर्भूतं स सूच्यानो प्रकृते पुरुषान्वरम् एवं ध्यायति यो नित्यं स योगी योगिनानवरः नमो गणपतये नमो गणपतये नमः गणपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये